संतु सर्वनिन्द्रावन्दो मरुतो विष्णुरग्निः मम अन्तरिक्षमुरुगोपमस्तु मह्यं वातः पवतां कामे अस्मिन् मयि देवा द्रविणमाजन्तां मय्याशीरस्तु मयि देवहूतिः दैव्या होतारावनिषन्तपूर्वेरिष्टास्यां तनुवास्वीराः मह्यं यजन्त मम यानि हव्याकूतिः सत्यां न सोमे अस्तु एनो मानिगां कदमच्चनाहं विश्वे देवासो अधिगोचता मे देवी षडर्वेरुणः प्रणोद विश्वे देवासयः कवीनां कविं कवीनामुपमश्रवस्तमं कवीनां कवीनां हिरण्यगर्भाभ्यां नमः शजीपुरन्दराभ्यां नमः अरुन्धतीप्रतिष्ठाभ्यां नमः श्री सीतारामाभ्यां नमः इकडुन्न देवतలందరికీ నమస్కారం చేసుకోండి सर्वेभ्यो ब्राह्मणेभ्यो वेदविद्भ्यो महाजनेभ्यो नमो नमः आचम्या केशवाय नमः नारायणाय नमः माधवाय नमः गोविंदाय नमः विष्णुवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेव श्रीयकान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् బయలుదేరచ్చు 39లో కూడా కుదిరితే నామినేషన్ వేసేసారు బయలుదేరు 14 నిమిషాలు 39 నిమిషాలకి అక్కడ చక్కగా ఆఫీస్కి వెళ్ళి బయలుదేరు నేను లేదన్నా ఉన్నా కానీ 2 చేసి మీరు కూడా వెరీ గుడ్ జై తెలంగాణ